जपाकुसुम संकासं काश्यपेयं महाद्युतिं तमोरिं सर्वपापघ्नं प्रणतोस्मि दिवाकरं। दधिशङ्खतुषाराभं क्षीरोदार्णवसंभवं नमामि शशिनं सोमं शंभोर्मकुटभूषणं। धरणीगर्भसंभूतं विद्युत्कान्तिसमप्रभं कुमारं शक्तिहस्तं तं मंगलं प्रणमाम्यहं। प्रियंगुकलिकाश्यामं रूपेण प्रतिमं बुधं सौम्यं सौम्यगुणोपेतं तं बुधं प्रणमाम्यहं। देवानांच ऋषीणांच गुरुं कांचन सन्निभं बुद्धिमंतं त्रिलोकेशं तं नमामि बृहस्पतिं। हिमकुंदमृणालाभं दैत्यानां परमं गुरुं सर्वशास्त्र प्रवक्तारं भार्गवं प्रणमाम्यहं। नीलांचन समाभासं रविपुत्रं यमाग्रजं छायामार्तांडसंभूतं तं नमामि शनैश्चरं। अर्थकायं महावीरं चंद्रादित्यविमर्दनं सिंहिकागर्भसंभूतं तं राहुं प्रणमाम्यहं। फलासपुष्पसंकासं तारकाग्रहमस्तकं रौद्रं रौद्रात्मकं घोरं तं केतुं प्रणमाम्यहं। इति व्यासमुखोद्गीतं यः पठेत् सुसमाहितः दिवावाय दिवारात्रौ विघ्नशान्तिर्भविष्यति। नरनारी नृपाणाञ्च भवेद् दुःस्वप्ननाशनम् ऐश्वर्यमतुलं तेषां आरोग्यं पुष्टिवर्धनं। ग्रहनक्षत्रजाः पीडा तस्कराग्निसमुद्भवाः ताः सर्वा प्रसमं यान्ति व्यासो ब्रूतेन संशयः। आदित्याय च सोमाय मंगलाय बुधाय च गुरुशुक्रशनिभ्यश्च राहवे केतवे नमः। जपाकुसुमसंकासं काश्यपेयं महाद्युतिं तमोरिं सर्वपापघ्नं प्रणतोस्मि दिवाकरं। दधिशङ्खतुषाराभं क्षीरोदार्णवसंभवं नमामि शशिनं सोमं शंभोर्मकुटभूषणं। धरणीगर्भसंभूतं विद्युत्कान्तिसमप्रभं कुमारं शक्तिहस्तं तं मंगलं प्रणमाम्यहं। प्रियंगुकलिकाश्यामं रूपेण प्रतिमं बुधं सौम्यं सौम्यगुणोपेतं तं बुधं प्रणमाम्यहं। देवानांच ऋषीणांच गुरुं कांचन सन्निभं बुद्धिमंतं त्रिलोकेशं तं नमामि बृहस्पतिं। हिमकुंदमृणालाभं दैत्यानां परमं गुरुं सर्वशास्त्र प्रवक्तारं भार्गवं प्रणमाम्यहं। नीलांचन समाभासं रविपुत्रं यमाग्रजं छायामार्तांडसंभूतं तं नमामि शनैश्चरं। अर्थकायं महावीरं चंद्रादित्यविमर्दनं सिंहिकागर्भसंभूतं तं राहुं प्रणमाम्यहं। फलासपुष्पसंकासं तारकाग्रहमस्तकं रौद्रं रौद्रात्मकं घोरं तं केतुं प्रणमाम्यहं। इति व्यासमुखोद्गीतं यः पठेत् सुसमाहितः
दिवा वा यदि वा रात्रौ विघ्न शान्तिर्भविष्यति। नर नारी नृपाणाञ्च भवेद् दुःस्वप्ननाशनम्। ऐश्वर्यमतुलं तेषां आरोग्यं पुष्टिवर्धनम्। ग्रह नक्षत्र जाः पीडा तस्कराग्नि समुद्भवाः ताः सर्वा प्रसमं यान्ति व्यासो ब्रूतेन संशयः। आदित्याय च सोमाय मंगलाय बुधाय च गुरुशुक्रशनिभ्यश्च राहवे केतवे नमः। जपाकुसुमसङ्कासं काश्यपेयं महाद्युतिं तमोरिं सर्वपापघ्नं प्रणतोऽस्मि दिवाकरं। दधिशङ्खतुषाराभं क्षीरोदार्णवसंभवं नमामि शशिनं सोमं शम्भोर्मकुटभूषणं। धरणीगर्भसम्भूतं विद्युत्कान्तिसमप्रभं कुमारं शक्तिहस्तं तं मङ्गलं प्रणमाम्यहम्। प्रियङ्गुकलिकाश्यामं रूपेण प्रतिमं बुधं सौम्यं सौम्यगुणोपेतं तं बुधं प्रणमाम्यहम्। देवानाञ्च ऋषीणाञ्च गुरुं काञ्चनसन्निभं बुद्धिमन्तं त्रिलोकेशं तं नमामि बृहस्पतिं। हिमकुन्दमृणालाभं दैत्यानां परमं गुरुं सर्वशास्त्रप्रवक्तारं भार्गवं प्रणमाम्यहम्। नीलाञ्चनसमाभासं रविपुत्रं यमाग्रजं छायामार्ताण्डसम्भूतं तं नमामि शनैश्चरम्। अर्थकायं महावीरं चन्द्रादित्यविमर्दनं सिंहिकागर्भसम्भूतं तं राहुं प्रणमाम्यहम्। फलासपुष्पसङ्कासं तारकाग्रहमस्तकं रौद्रं रौद्रात्मकं घोरं तं केतुं प्रणमाम्यहम्। इति व्यासमुखोद्गीतं यः पठेत् सुसमाहितः। दिवा वा यदि वा रात्रौ विघ्नशान्तिर्भविष्यति। नर नारी नृपाणाञ्च भवेद् दुःस्वप्ननाशनम्। ऐश्वर्यमतुलं तेषाम् आरोग्यं पुष्टिवर्धनम्। ग्रह नक्षत्र जाः पीडा तस्कराग्नि समुद्भवाः ताः सर्वा प्रसमं यान्ति व्यासो ब्रूतेन संशयः। आदित्याय च सोमाय मंगलाय बुधाय च गुरुशुक्रशनिभ्यश्च राहवे केतवे नमः। जपाकुसुमसङ्कासं काश्यपेयं महाद्युतिं तमोरिं सर्वपापघ्नं प्रणतोऽस्मि दिवाकरं। दधिशङ्खतुषाराभं क्षीरोदार्णवसंभवं नमामि शशिनं सोमं शम्भोर्मकुटभूषणं। धरणीगर्भसम्भूतं विद्युत्कान्तिसमप्रभं कुमारं शक्तिहस्तं तं मङ्गलं प्रणमाम्यहम्। प्रियङ्गुकलिकाश्यामं रूपेण प्रतिमं बुधं सौम्यं सौम्यगुणोपेतं तं बुधं प्रणमाम्यहम्। देवानाञ्च ऋषीणाञ्च गुरुं काञ्चनसन्निभं बुद्धिमन्तं त्रिलोकेशं तं नमामि बृहस्पतिं। हिमकुन्दमृणालाभं दैत्यानां परमं गुरुं सर्वशास्त्रप्रवक्तारं भार्गवं प्रणमाम्यहम्। नीलाञ्चनसमाभासं
रविपुत्रं यमाग्रजं छायामार्ताण्डसंभूतं तं नमामि शनैश्चरम्। अर्थकायं महावीरं चंद्रादित्यविमर्दनं सिंहिकागर्भसंभूतं तं राहुं प्रणमाम्यहम्। फलासपुष्पसंकासं तारकाग्रहमस्तकं रौद्रं रौद्रात्मकं घोरं तं केतुं प्रणमाम्यहम्। इति व्यासमुखोद्गीतं यः पठेत् सुसमाहितः दिवा वा यदि वा रात्रौ विघ्नशान्तिर्भविष्यति। नरनारी नृपाणाञ्च भवेद् दुःस्वप्ननाशनम् ऐश्वर्यमतुलं तेषाम् आरोग्यं पुष्टिवर्धनम्। ग्रहनक्षत्रजाः पीडा तस्कराग्निसमुद्भवाः ताः सर्वा प्रसमं यान्ति व्यासो ब्रूतेन संशयः। आदित्याय च सोमाय मंगलाय बुधाय च गुरुशुक्रशनिभ्यश्च राहवे केतवे नमः। जपाकुसुमसंकासं काश्यपेयं महाद्युतिं तमोरिं सर्वपापघ्नं प्रणतोऽस्मि दिवाकरं। दधिशङ्खतुषाराभं क्षीरोदार्णवसंभवं नमामि शशिनं सोमं शंभोर्मकुटभूषणं। धरणीगर्भसंभूतं विद्युत्कान्तिसमप्रभं कुमारं शक्तिहस्तं तं मंगलं प्रणमाम्यहम्। प्रियंगुकलिकाश्यामं रूपेण प्रतिमं बुधं सौम्यं सौम्यगुणोपेतं तं बुधं प्रणमाम्यहम्। देवानांच ऋषीणांच गुरुं कांचन सन्निभं बुद्धिमंतं त्रिलोकेशं तं नमामि बृहस्पतिं। हिमकुंदमृणालाभं दैत्यानां परमं गुरुं सर्वशास्त्र प्रवक्तारं भार्गवं प्रणमाम्यहम्। नीलांचन समाभासं रविपुत्रं यमाग्रजं छायामार्ताण्डसंभूतं तं नमामि शनैश्चरम्। अर्थकायं महावीरं चंद्रादित्यविमर्दनं सिंहिकागर्भसंभूतं तं राहुं प्रणमाम्यहम्। फलासपुष्पसंकासं तारकाग्रहमस्तकं रौद्रं रौद्रात्मकं घोरं तं केतुं प्रणमाम्यहम्। इति व्यासमुखोद्गीतं यः पठेत् सुसमाहितः दिवा वा यदि वा रात्रौ विघ्नशान्तिर्भविष्यति। नरनारी नृपाणाञ्च भवेद् दुःस्वप्ननाशनम् ऐश्वर्यमतुलं तेषाम् आरोग्यं पुष्टिवर्धनम्। ग्रहनक्षत्रजाः पीडा तस्कराग्निसमुद्भवाः ताः सर्वा प्रसमं यान्ति व्यासो ब्रूतेन संशयः। आदित्याय च सोमाय मंगलाय बुधाय च गुरुशुक्रशनिभ्यश्च राहवे केतवे नमः। जपाकुसुमसंकासं काश्यपेयं महाद्युतिं तमोरिं सर्वपापघ्नं प्रणतोऽस्मि दिवाकरं। दधिशङ्खतुषाराभं क्षीरोदार्णवसंभवं नमामि शशिनं सोमं शंभोर्मकुटभूषणं। धरणीगर्भसंभूतं विद्युत्कान्तिसमप्रभं कुमारं शक्तिहस्तं तं मंगलं प्रणमाम्यहम्।
प्रियङ्गुकलिकाश्यामं रूपेण प्रतिमम्बुधं सौम्यं सौम्यगुणोपेतं तं बुधं प्रणमाम्यहम्। देवानाञ्च ऋषीणाञ्च गुरुं काञ्चन सन्निभं बुद्धिमन्तं त्रिलोकेशं तं नमामि बृहस्पतिम्। हिमकुन्दमृणालाभं दैत्यानां परमं गुरुं सर्वशास्त्रप्रवक्तारं भार्गवं प्रणमाम्यहम्। नीलाञ्चनसमाभासं रविपुत्रं यमाग्रजं छायामार्ताण्डसम्भूतं तं नमामि शनैश्चरम्। अर्थकायं महावीरं चन्द्रादित्यविमर्दनं सिंहिकागर्भसम्भूतं तं राहुं प्रणमाम्यहम्। फलासपुष्पसङ्कासं तारकाग्रहमस्तकं रौद्रं रौद्रात्मकं घोरं तं केतुं प्रणमाम्यहम्। इति व्यासमुखोद्गीतं यः पठेत् सुसमाहितः दिवा वा यदि वा रात्रौ विघ्नशान्तिर्भविष्यति। नरनारी नृपाणाञ्च भवेद्दुःस्वप्ननाशनम् ऐश्वर्यमतुलं तेषाम् आरोग्यं पुष्टिवर्धनम्। ग्रहनक्षत्रजाः पीडा तस्कराग्निसमुद्भवाः ताः सर्वा प्रसमं यान्ति व्यासो ब्रूतेन संशयः। आदित्याय च सोमाय मङ्गलाय बुधाय च गुरुशुक्रशनिभ्यश्च राहवे केतवे नमः। जपाकुसुमसङ्कासं काश्यपेयं महाद्युतिं तमोरिं सर्वपापघ्नं प्रणतोऽस्मि दिवाकरम्। दधिशङ्खतुषाराभं क्षीरोदार्णवसम्भवं नमामि शशिनं सोमं शम्भोर्मकुटभूषणं। धरणीगर्भसम्भूतं विद्युत्कान्तिसमप्रभं कुमारं शक्तिहस्तं तं मङ्गलं प्रणमाम्यहम्। प्रियङ्गुकलिकाश्यामं रूपेण प्रतिमम्बुधं सौम्यं सौम्यगुणोपेतं तं बुधं प्रणमाम्यहम्। देवानाञ्च ऋषीणाञ्च गुरुं काञ्चन सन्निभं बुद्धिमन्तं त्रिलोकेशं तं नमामि बृहस्पतिम्। हिमकुन्दमृणालाभं दैत्यानां परमं गुरुं सर्वशास्त्रप्रवक्तारं भार्गवं प्रणमाम्यहम्। नीलाञ्चनसमाभासं रविपुत्रं यमाग्रजं छायामार्ताण्डसम्भूतं तं नमामि शनैश्चरम्। अर्थकायं महावीरं चन्द्रादित्यविमर्दनं सिंहिकागर्भसम्भूतं तं राहुं प्रणमाम्यहम्। फलासपुष्पसङ्कासं तारकाग्रहमस्तकं रौद्रं रौद्रात्मकं घोरं तं केतुं प्रणमाम्यहम्। इति व्यासमुखोद्गीतं यः पठेत् सुसमाहितः दिवा वा यदि वा रात्रौ विघ्नशान्तिर्भविष्यति। नरनारी नृपाणाञ्च भवेद्दुःस्वप्ननाशनम् ऐश्वर्यमतुलं तेषाम् आरोग्यं पुष्टिवर्धनम्। ग्रहनक्षत्रजाः पीडा तस्कराग्निसमुद्भवाः ताः सर्वा प्रसमं यान्ति व्यासो ब्रूतेन संशयः। आदित्याय च सोमाय मङ्गलाय बुधाय च गुरुशुक्रशनिभ्यश्च राहवे केतवे नमः।
जपाकुसुमसङ्कासं काश्यपेयं महाद्युतिं तमोरिं सर्वपापघ्नं प्रणतोऽस्मि दिवाकरं दधिशङ्खतुषाराभं क्षीरोदार्णवसंभवं नमामि शशिनं सोमं शम्भोर्मकुटभूषणं धरणीगर्भसम्भूतं विद्युत्कान्तिसमप्रभं कुमारं शक्तिहस्तं तं मङ्गलं प्रणमाम्यहं प्रियङ्गुकलिकाश्यामं रूपेण प्रतिमं बुधं सौम्यं सौम्यगुणोपेतं तं बुधं प्रणमाम्यहं देवानाञ्च ऋषीणाञ्च गुरुं काञ्चनसन्निभं बुद्धिमन्तं त्रिलोकेशं तं नमामि बृहस्पतिं हिमकुन्दमृणालाभं दैत्यानां परमं गुरुं सर्वशास्त्रप्रवक्तारं भार्गवं प्रणमाम्यहं नीलाञ्चनसमाभासं रविपुत्रं यमाग्रजं छायामार्ताण्डसम्भूतं तं नमामि शनैश्चरम् अर्थकायं महावीरं चन्द्रादित्यविमर्दनं सिंहिकागर्भसम्भूतं तं राहुं प्रणमाम्यहं फलासपुष्पसङ्कासं तारकाग्रहमस्तकं रौद्रं रौद्रात्मकं घोरं तं केतुं प्रणमाम्यहम् इति व्यासमुखोद्गीतं यः पठेत् सुसमाहितः दिवा वा यदि वा रात्रौ विघ्नशान्तिर्भविष्यति नरनारी नृपाणाञ्च भवेद्दुःस्वप्ननाशनम् ऐश्वर्यमतुलं तेषाम् आरोग्यं पुष्टिवर्धनं ग्रहनक्षत्रजाः पीडा तस्कराग्निसमुद्भवाः ताः सर्वा प्रसमं यान्ति व्यासो ब्रूतेन संशयः आदित्याय च सोमाय मङ्गलाय बुधाय च गुरुशुक्रशनिभ्यश्च राहवे केतवे नमः जपाकुसुमसङ्कासं काश्यपेयं महाद्युतिं तमोरिं सर्वपापघ्नं प्रणतोऽस्मि दिवाकरं दधिशङ्खतुषाराभं क्षीरोदार्णवसंभवं नमामि शशिनं सोमं शम्भोर्मकुटभूषणं धरणीगर्भसम्भूतं विद्युत्कान्तिसमप्रभं कुमारं शक्तिहस्तं तं मङ्गलं प्रणमाम्यहं प्रियङ्गुकलिकाश्यामं रूपेण प्रतिमं बुधं सौम्यं सौम्यगुणोपेतं तं बुधं प्रणमाम्यहं देवानाञ्च ऋषीणाञ्च गुरुं काञ्चनसन्निभं बुद्धिमन्तं त्रिलोकेशं तं नमामि बृहस्पतिं हिमकुन्दमृणालाभं दैत्यानां परमं गुरुं सर्वशास्त्रप्रवक्तारं भार्गवं प्रणमाम्यहं नीलाञ्चनसमाभासं रविपुत्रं यमाग्रजं छायामार्ताण्डसम्भूतं तं नमामि शनैश्चरम् अर्थकायं महावीरं चन्द्रादित्यविमर्दनं सिंहिकागर्भसम्भूतं तं राहुं प्रणमाम्यहं फलासपुष्पसङ्कासं तारकाग्रहमस्तकं रौद्रं रौद्रात्मकं घोरं तं केतुं प्रणमाम्यहम् इति व्यासमुखोद्गीतं यः पठेत् सुसमाहितः
दिवा वा यदि वा रात्रौ विघ्न शान्तिर्भविष्यति। नर नारी नृपाणाञ्च भवेद् दुःस्वप्ननाशनम्। ऐश्वर्यमतुलं तेषां आरोग्यं पुष्टिवर्धनम्। ग्रह नक्षत्र जाः पीडा तस्कराग्नि समुद्भवाः ताः सर्वा प्रसमं यान्ति व्यासो ब्रूतेन संशयः। आदित्याय च सोमाय मंगलाय बुधाय च गुरुशुक्रशनिभ्यश्च राहवे केतवे नमः। जपाकुसुमसङ्कासं काश्यपेयं महाद्युतिं तमोरिं सर्वपापघ्नं प्रणतोऽस्मि दिवाकरं। दधिशङ्खतुषाराभं क्षीरोदार्णवसंभवं नमामि शशिनं सोमं शम्भोर्मकुटभूषणं। धरणीगर्भसम्भूतं विद्युत्कान्तिसमप्रभं कुमारं शक्तिहस्तं तं मङ्गलं प्रणमाम्यहम्। प्रियङ्गुकलिकाश्यामं रूपेण प्रतिमं बुधं सौम्यं सौम्यगुणोपेतं तं बुधं प्रणमाम्यहम्। देवानाञ्च ऋषीणाञ्च गुरुं काञ्चनसन्निभं बुद्धिमन्तं त्रिलोकेशं तं नमामि बृहस्पतिं। हिमकुन्दमृणालाभं दैत्यानां परमं गुरुं सर्वशास्त्रप्रवक्तारं भार्गवं प्रणमाम्यहम्। नीलाञ्चनसमाभासं रविपुत्रं यमाग्रजं छायामार्ताण्डसम्भूतं तं नमामि शनैश्चरम्। अर्थकायं महावीरं चन्द्रादित्यविमर्दनं सिंहिकागर्भसम्भूतं तं राहुं प्रणमाम्यहम्। फलासपुष्पसङ्कासं तारकाग्रहमस्तकं रौद्रं रौद्रात्मकं घोरं तं केतुं प्रणमाम्यहम्। इति व्यासमुखोद्गीतं यः पठेत् सुसमाहितः। दिवा वा यदि वा रात्रौ विघ्नशान्तिर्भविष्यति। नर नारी नृपाणाञ्च भवेद् दुःस्वप्ननाशनम्। ऐश्वर्यमतुलं तेषाम् आरोग्यं पुष्टिवर्धनम्। ग्रह नक्षत्र जाः पीडा तस्कराग्नि समुद्भवाः ताः सर्वा प्रसमं यान्ति व्यासो ब्रूतेन संशयः। आदित्याय च सोमाय मंगलाय बुधाय च गुरुशुक्रशनिभ्यश्च राहवे केतवे नमः। जपाकुसुमसङ्कासं काश्यपेयं महाद्युतिं तमोरिं सर्वपापघ्नं प्रणतोऽस्मि दिवाकरं। दधिशङ्खतुषाराभं क्षीरोदार्णवसंभवं नमामि शशिनं सोमं शम्भोर्मकुटभूषणं। धरणीगर्भसम्भूतं विद्युत्कान्तिसमप्रभं कुमारं शक्तिहस्तं तं मङ्गलं प्रणमाम्यहम्। प्रियङ्गुकलिकाश्यामं रूपेण प्रतिमं बुधं सौम्यं सौम्यगुणोपेतं तं बुधं प्रणमाम्यहम्। देवानाञ्च ऋषीणाञ्च गुरुं काञ्चनसन्निभं बुद्धिमन्तं त्रिलोकेशं तं नमामि बृहस्पतिं। हिमकुन्दमृणालाभं दैत्यानां परमं गुरुं सर्वशास्त्रप्रवक्तारं भार्गवं प्रणमाम्यहम्। नीलाञ्चनसमाभासं
रविपुत्रं यमाग्रजं छायामार्ताण्डसंभूतं तं नमामि शनैश्चरम्। अर्थकायं महावीरं चंद्रादित्यविमर्दनं सिंहिकागर्भसंभूतं तं राहुं प्रणमाम्यहम्। फलासपुष्पसंकासं तारकाग्रहमस्तकं रौद्रं रौद्रात्मकं घोरं तं केतुं प्रणमाम्यहम्। इति व्यासमुखोद्गीतं यः पठेत् सुसमाहितः दिवा वा यदि वा रात्रौ विघ्नशान्तिर्भविष्यति। नरनारी नृपाणाञ्च भवेद् दुःस्वप्ननाशनम् ऐश्वर्यमतुलं तेषाम् आरोग्यं पुष्टिवर्धनम्। ग्रहनक्षत्रजाः पीडा तस्कराग्निसमुद्भवाः ताः सर्वा प्रसमं यान्ति व्यासो ब्रूतेन संशयः। आदित्याय च सोमाय मंगलाय बुधाय च गुरुशुक्रशनिभ्यश्च राहवे केतवे नमः। जपाकुसुमसंकासं काश्यपेयं महाद्युतिं तमोरिं सर्वपापघ्नं प्रणतोऽस्मि दिवाकरं। दधिशङ्खतुषाराभं क्षीरोदार्णवसंभवं नमामि शशिनं सोमं शंभोर्मकुटभूषणं। धरणीगर्भसंभूतं विद्युत्कान्तिसमप्रभं कुमारं शक्तिहस्तं तं मंगलं प्रणमाम्यहम्। प्रियंगुकलिकाश्यामं रूपेण प्रतिमं बुधं सौम्यं सौम्यगुणोपेतं तं बुधं प्रणमाम्यहम्। देवानांच ऋषीणांच गुरुं काञ्चनसन्निभं बुद्धिमन्तं त्रिलोकेशं तं नमामि बृहस्पतिं। हिमकुन्दमृणालाभं दैत्यानां परमं गुरुं सर्वशास्त्रप्रवक्तारं भार्गवं प्रणमाम्यहम्। नीलाञ्चनसमाभासं रविपुत्रं यमाग्रजं छायामार्ताण्डसंभूतं तं नमामि शनैश्चरम्। अर्थकायं महावीरं चंद्रादित्यविमर्दनं सिंहिकागर्भसंभूतं तं राहुं प्रणमाम्यहम्। फलासपुष्पसंकासं तारकाग्रहमस्तकं रौद्रं रौद्रात्मकं घोरं तं केतुं प्रणमाम्यहम्। इति व्यासमुखोद्गीतं यः पठेत् सुसमाहितः दिवा वा यदि वा रात्रौ विघ्नशान्तिर्भविष्यति। नरनारी नृपाणाञ्च भवेद् दुःस्वप्ननाशनम् ऐश्वर्यमतुलं तेषाम् आरोग्यं पुष्टिवर्धनम्। ग्रहनक्षत्रजाः पीडा तस्कराग्निसमुद्भवाः ताः सर्वा प्रसमं यान्ति व्यासो ब्रूतेन संशयः। आदित्याय च सोमाय मंगलाय बुधाय च गुरुशुक्रशनिभ्यश्च राहवे केतवे नमः। जपाकुसुमसंकासं काश्यपेयं महाद्युतिं तमोरिं सर्वपापघ्नं प्रणतोऽस्मि दिवाकरं। दधिशङ्खतुषाराभं क्षीरोदार्णवसंभवं नमामि शशिनं सोमं शंभोर्मकुटभूषणं। धरणीगर्भसंभूतं विद्युत्कान्तिसमप्रभं कुमारं शक्तिहस्तं तं मंगलं प्रणमाम्यहम्।
प्रियङ्गुकलिकाश्यामं रूपेण प्रतिमम्बुधं सौम्यं सौम्यगुणोपेतं तं बुधं प्रणमाम्यहम्। देवानाञ्च ऋषीणाञ्च गुरुं काञ्चन सन्निभं बुद्धिमन्तं त्रिलोकेशं तं नमामि बृहस्पतिं। हिमकुन्दमृणालाभं दैत्यानां परमं गुरुं सर्वशास्त्रप्रवक्तारं भार्गवं प्रणमाम्यहम्। नीलाञ्चनसमाभासं रविपुत्रं यमाग्रजं छायामार्ताण्डसम्भूतं तं नमामि शनैश्चरम्। अर्थकायं महावीरं चन्द्रादित्यविमर्दनं सिंहिकागर्भसम्भूतं तं राहुं प्रणमाम्यहम्। फलासपुष्पसङ्कासं तारकाग्रहमस्तकं रौद्रं रौद्रात्मकं घोरं तं केतुं प्रणमाम्यहम्। इति व्यासमुखोद्गीतं यः पठेत् सुसमाहितः। दिवा वा यदि वा रात्रौ विघ्नशान्तिर्भविष्यति। नरनारी नृपाणाञ्च भवेद्दुःस्वप्ननाशनम्। ऐश्वर्यमतुलं तेषाम् आरोग्यं पुष्टिवर्धनम्। ग्रहनक्षत्रजाः पीडा तस्कराग्निसमुद्भवाः ताः सर्वा प्रसमं यान्ति व्यासो ब्रूतेन संशयः। आदित्याय च सोमाय मङ्गलाय बुधाय च गुरुशुक्रशनिभ्यश्च राहवे केतवे नमः। जपाकुसुमसङ्कासं काश्यपेयं महाद्युतिं तमोरिं सर्वपापघ्नं प्रणतोऽस्मि दिवाकरम्। दधिशङ्खतुषाराभं क्षीरोदार्णवसम्भवं नमामि शशिनं सोमं शम्भोर्मकुटभूषणं। धरणीगर्भसम्भूतं विद्युत्कान्तिसमप्रभं कुमारं शक्तिहस्तं तं मङ्गलं प्रणमाम्यहम्। प्रियङ्गुकलिकाश्यामं रूपेण प्रतिमम्बुधं सौम्यं सौम्यगुणोपेतं तं बुधं प्रणमाम्यहम्। देवानाञ्च ऋषीणाञ्च गुरुं काञ्चन सन्निभं बुद्धिमन्तं त्रिलोकेशं तं नमामि बृहस्पतिं। हिमकुन्दमृणालाभं दैत्यानां परमं गुरुं सर्वशास्त्रप्रवक्तारं भार्गवं प्रणमाम्यहम्। नीलाञ्चनसमाभासं रविपुत्रं यमाग्रजं छायामार्ताण्डसम्भूतं तं नमामि शनैश्चरम्। अर्थकायं महावीरं चन्द्रादित्यविमर्दनं सिंहिकागर्भसम्भूतं तं राहुं प्रणमाम्यहम्। फलासपुष्पसङ्कासं तारकाग्रहमस्तकं रौद्रं रौद्रात्मकं घोरं तं केतुं प्रणमाम्यहम्। इति व्यासमुखोद्गीतं यः पठेत् सुसमाहितः। दिवा वा यदि वा रात्रौ विघ्नशान्तिर्भविष्यति। नरनारी नृपाणाञ्च भवेद्दुःस्वप्ननाशनम्। ऐश्वर्यमतुलं तेषाम् आरोग्यं पुष्टिवर्धनम्। ग्रहनक्षत्रजाः पीडा तस्कराग्निसमुद्भवाः ताः सर्वा प्रसमं यान्ति व्यासो ब्रूतेन संशयः। आदित्याय च सोमाय मङ्गलाय बुधाय च गुरुशुक्रशनिभ्यश्च राहवे केतवे नमः।
जपाकुसुमसङ्कासं काश्यपेयं महाद्युतिं तमोरिं सर्वपापघ्नं प्रणतोऽस्मि दिवाकरं दधिशङ्खतुषाराभं क्षीरोदार्णवसंभवं नमामि शशिनं सोमं शम्भोर्मकुटभूषणं धरणीगर्भसम्भूतं विद्युत्कान्तिसमप्रभं कुमारं शक्तिहस्तं तं मङ्गलं प्रणमाम्यहं प्रियङ्गुकलिकाश्यामं रूपेण प्रतिमं बुधं सौम्यं सौम्यगुणोपेतं तं बुधं प्रणमाम्यहं देवानाञ्च ऋषीणाञ्च गुरुं काञ्चनसन्निभं बुद्धिमन्तं त्रिलोकेशं तं नमामि बृहस्पतिं हिमकुन्दमृणालाभं दैत्यानां परमं गुरुं सर्वशास्त्रप्रवक्तारं भार्गवं प्रणमाम्यहं नीलाञ्चनसमाभासं रविपुत्रं यमाग्रजं छायामार्ताण्डसम्भूतं तं नमामि शनैश्चरम् अर्थकायं महावीरं चन्द्रादित्यविमर्दनं सिंहिकागर्भसम्भूतं तं राहुं प्रणमाम्यहं फलासपुष्पसङ्कासं तारकाग्रहमस्तकं रौद्रं रौद्रात्मकं घोरं तं केतुं प्रणमाम्यहम् इति व्यासमुखोद्गीतं यः पठेत् सुसमाहितः दिवा वा यदि वा रात्रौ विघ्नशान्तिर्भविष्यति नरनारीनृपाणाञ्च भवेद्दुःस्वप्ननाशनम् ऐश्वर्यमतुलं तेषाम् आरोग्यं पुष्टिवर्धनं ग्रहनक्षत्रजाः पीडा तस्कराग्निसमुद्भवाः ताः सर्वा प्रसमं यान्ति व्यासो ब्रूतेन संशयः आदित्याय च सोमाय मङ्गलाय बुधाय च गुरुशुक्रशनिभ्यश्च राहवे केतवे नमः।